कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे राम हरे हरे राम राम हरे राम हरे राम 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 हरे हरे राम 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 हरे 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 Hare Krishna. Today we will learn Srimad Bhagavatam. We are in the fifth canto from 18th chapter, 12th verse. We will learn today. All of you repeat after me. Om Namo Bhagavate Vasudevaya. ओम ॐ नमो नमो भगवते वासुदेवाय वासुदेवाय Yasya यस्य Asti अस्ति Bhaktihi भक्तिः Bhagavati भगवती भगवती Akinchana अकिंचना अकिञ्चना Sarvaihi सर्वैः सर्वैः Gunaihi गुणैः Tatra तत्र तत्र Samasate समासे Suraha. सूराः It is Suraha सुराः Arau हरौ Abhaktasya भक्तस्य Utaha कुतः Mahat Gunaha महद्गुणाः Manorathena मनोरथेन मनोरथेन Asati असति असति Dhavataha धावतः Bahihi. बहिः Line by line sitting here. Yasyasti bhaktir bhagavat yakinchana यस्यास्ति भक्तिर्भगवत् किञ्चन भगवती अकिंचना। और एक बार यस्यास्ति भक्तिर भगवत यकिंचना यस्यास्ति भक्तिर्भगवत् किञ्चन किंचना सर्वैर्गुणैस्तत्र समासते सुराः सर्वैः गुणैः गुणैस्तत्र समासते समासते सुराः सुराः वन मोर टाइम सर्वैर्गुणैस्तत्र समासते सुराः सर्वैः गुणैः तत्र समासते सुराः अरावभक्तस्य कुतो महद्गुणाः अरावभक्तस्य अरावभक्तस्य कुतो कुतो महद्गुणाः महद्गुणा गुणाः बोलना है ठीक है गुणाः हरावभक्तस्य कुतो महद्गुणाः अरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः मनोरथेन धावतो बहिः और एक बार मनोरथेना सति धावतो बहिः दो लाइन एक साथ यस्यास्ति भक्तिर्भगवत् यकिंचना सर्वैर्गुणैस्तत्र समासते सुराः
यस्यास्ति भक्तिर्भगवत्किञ्चन सर्वैर्गुणैः समासते सुराः गुणैः स्तुतः समासते सुरा. Request the devotees not to talk in between. हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः. हरावभक्तो मनोरथेन धावतो बहिः. अभी पूरा श्लोक. यस्यास्ति भक्तिर्भगवत्यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः. यस्यास्ति भक्तिर्भगवत्किञ्चन सर्वैर्गुणैस्तमासते सुराः हरावभक्तो महद्गुणाः मनोरथेन सति धावतो बहिः. ट्रांसलेशन एक बार पढ़ेंगे. All the demigods and their exalted qualities, such as religion, knowledge, and renunciation, become manifest in the body of one who has developed unalloyed devotion for the Supreme Personality of Godhead, Vasudeva. On the other hand, a person devoid of devotional service and engaged in material activities has no good qualities. Even if he is adept at the practice of mystic yoga or the honest endeavor of maintaining his family and relatives, he must be driven by his own mental speculations and must engage in the service of Lord's external energy. How can there be any good qualities in such a man? Hare Krishna. ट्यून में सीखेंगे लाइन बाय लाइन. यस्यास्ति भक्तिर्भगवत्यकिंचन यस्यास्ति भक्तिर्भगवत्किञ्चन यस्यास्ति भक्तिर्भगवत्यकिंचन यस्यास्ति भक्तिर्भगवत्किञ्चन सर्वैर्गुणैस्तत्र समासते सुराः सर्वैर्गुणैस्तमासते सुराः सर्वैर्गुणैस्तत्र समासते सुराः सर्वैर्गुणैस्तमासते सुराः हरावभक्तस्य कुतो महद्गुणाः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः अभी दो लाइन एक साथ. यस्यास्ति भक्तिर्भगवत्यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः यस्यास्ति भक्तिर्भगवत्किञ्चन सर्वैर्गुणैस्तमासते सुराः यस्यास्ति भक्तिर्भगवत्यकिंचन
यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः पूरा श्लोक यस्यास्ति भक्तिर्भगवत्यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः यस्यास्ति समासते सुरः One more time. यस्यास्ति भक्तिर्भगवत्यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः समासते सुरः हरावभक्तस्य कुतो महद्गुणाः मनोरथेन सति धावतो बहिः। तो भगवत कृपा से और गुरु कृपा से 5th कैंटो का इम्पोर्टेंट वर्स इसी श्लोक के साथ संपन्न होता है। एक बार आज सीखा हुआ श्लोक मेरे से पारायण होगा, तो जस्ट लिसन। 5.18.12 यस्यास्ति भक्तिर्भगवत्यकिंचन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणाः मनोरथेना सति धावतो बहिः। रिपीट आफ्टर मी। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे That we conclude 5th canto important verses. Recording can be stopped.